बोलो गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद्भागवते एकादश स्कंधे अथ अष्टादशो अध्यायः। श्री भगवान उवाच। वनं विभिक्षुः पुत्रेषु भार्यां न्यस्य सहैव वा वन एव वसेच्छान्तश्च तृतीयं भागमायुषः कंदमूलफलैर्वन्यैर्मध्यैर्वृत्तिं प्रकल्पयेत् वशीतवल्कलं वासस्तृणर्पणाजिनानि च केसरोमन्खश्म अश्रुमलानि बिभ्रयाद्दतः न धावेदप्सु मज्जेत त्रिकालं स्थण्डिलेशयः। ग्रीष्मे तप्येत पञ्चाग्नीन् वर्षाश्वासार्षाज्जले आकण्ठमग्नः शिशिरे एवं व्रतस्तपश्चरेत् अग्निपक्वं समश्नीयात् कालपक्वमथापि वा उलूखलाश्मकुट्टो वा दन्तोलूखल एव वा स्वयं सञ्चिनुयात् सर्वम् आत्मनो वृत्तिकारणं देशकालबलाभिज्ञो नाददीतान्यदाहृतं वन्यैश्चरुपुरोडाशैर्निर्वपेत कालचोदितान् न तु श्रौतेन पशूनां मां यजेत वनाश्रमी। अग्निहोत्रं च दर्शश्च पूर्णमासश्च पूर्ववत् चातुर्मास्यानि च मुनेराम्नातानि च नैगमेः एवं चीर्णेन तपसा मुनिर्धर्मनिसन्ततः मां तपोमयमाराध्य ऋषिलोकादुपैति मां यस्त्वेतत्कृच्छ्रुत चीर्णं तपो निःश्रेयसं महत् कामायाल्पीयसे युञ्ज्यात् बालिशः कोपरस्ततः यदासौ नियमे कल्पो जरया जातवेपथुः आत्मन्यग्नीन् समारोप्य मच्चित्तोऽग्निं समाविशेत् यदा कर्म विपाकेषु लोकेषु निरयात्मसु विरागो जायते सम्यक् न्यस्ताग्निः प्रव्रजेत् ततः इष्ट्वा यथोपदेशं मां दत्त्वा सर्वस्वं ऋत्विजे अग्नीन् स्वप्राण आवेश्य निरपेक्षः परिव्रजेत् अग्नीन् स्वप्राण आवेश्य निरपेक्षः परिव्रजेत् विप्रस्य वै सन्न्यस्तो देवादारादिरूपिणः विघ्नान् कुर्वन्त्ययं यस्मान् आक्रम्य शमियात् परं विव्रयात् चेन्मुनिर्वासः कोऽपि नाच्छादनं परं त्यक्तं न दण्डपात्राभ्याम् अन्यत् किञ्चिदनापदि दृष्टिपूतं न्यसेत्पादं वस्त्रपूतं पिबेज्जलं सत्यपूतां वदेद्वाचं मनःपूतं समाचरेत् मौनानि हानिलायामा दण्डावाग्देहचेतसां न ह्येते यस्य सन्त्यङ्ग वेणुभिर्न भवेत् यतिः भिक्षां चतुर्षु वर्णेषु विगर्ह्यान् वर्जयंश्चरेत् सप्तागारान् संक्लिष्टांस्तुष्येल्लब्धेन तावता बहिर्जलाशयं गत्वा तत्रोपस्पृश्य वाग्यतः
विभज्य पावितं शेषं भुञ्जीता शेषुमाहृतम् एकश्चरेन्महीमेतां निस्सङ्गः संयतेन्द्रियः आत्मक्रीड आत्मरत आत्मवान् समदर्शनः विविक्तक्षेम शरणो मद्भाव विमलाशयः आत्मानं चिन्तयेदेकम् अभेदेन मया मुनिः अन्वीक्षितात्मनो बन्धं मोक्षं चाज्ञाननिष्ठया बन्ध इन्द्रियविक्षेपो मोक्ष एषां च संयमः तस्मान्नियम्य षड्वर्गं मद्भावेन चरेन्मुनिः विरक्तः क्षुल्लकामेभ्यो लब्ध्वात्मनि सुखं महत् पुरग्रामव्रजान् सार्थान् भिक्षार्थं प्रविशंश्चरेत् पुरग्रामव्रजान् सार्थान् भिक्षार्थं प्रविशंश्चरेत् पुण्यदेशसरिच्छैल वनाश्रमवतीं महीं वानप्रस्थाश्रमपदेशो अभीक्ष्णं भैक्ष्यम् आचरेत् संसिद्ध्यत्याशो सम्मोहः शुद्धसत्त्वः शीलान्धसा नैतद्वस्तुतया पश्येत् दृश्यमानं विनश्यति अशक्तचित्तो विरमेदि इहामुत्र चिकीर्षितात् यदेतदात्मनि जगन्मनो वाक्प्राणसङ्गतं सर्वं मायेति तर्केण स्वस्थस्त्यक्त्वा न तत् स्मरेत् ज्ञाननिष्ठो विरक्तो वा मद्भक्तो वा नपेक्षकः सालिङ्गानाश्रमास्त्यक्त्वा चरेद् विधिगोचरः बुधो बालकवत् क्रीडेत् कुशलो जडवच्चरेत् वदेदुन्मत्तवद् विद्वान् गोचर्यां नैगमश्चरेत् वेदवादरतो न स्यान् न पाखण्डी न हेतुकः शुष्कवादविवादेन कञ्चित् पक्षं समाश्रयेत् नोद्विजेत जनाद्धीरो जनं चोद्विजयेन्न तु अतिवादांस्तितिक्षेत् नावमन्येत कञ्चन देहमुद्दिश्य पशुवद् वैरं कुर्यान्न केनचित् एक एव परो ह्यात्मा भूतेष्वात्मन्यवस्थितः यथेन्दुरुदपात्रेषु भूतान्येकात्मकानि च अलब्ध्वा न विषीदेत् काले कालेशनं क्वचित् लब्ध्वा न हृष्येद् धृतिम् आनुभयं दैवतन्त्रितम् आहारार्थं समीहेत् युक्तं तत् प्राणधारणम् तत्त्वं विमृश्यते तेन तद्विज्ञाय विमुच्यते यदृच्छयोपपन्नान्नम् अद्याच्छ्रेष्ठमुता परं तथा वासस्तथा शय्यां प्राप्तं भजेन्मुनिः शौचम् आचमनं स्नानं न तु चोदनयाचरेत् अन्यांश्च नियमान् ज्ञानी यथाहं लीलेश्वरः नहि तस्य विकल्पाख्या या च मद्वीक्षया हता आदेहान्तात् क्वचित् ख्यातिस्ततः सम्पद्यते मया दुःखोदर्केषु कामेषु जातनिर्वेद आत्मवान् अजिज्ञासितम् अधर्मो गुरुं मुनिमुपाव्रजेत् तावत् परिचरेत् भक्तः श्रद्धावान् अनसूयकः। एक श्लोक की लाइन छूट गई थी।
शौचम् आचमनं स्नानं न तु चोदनयाचरेत्। अन्याश्च नियमान् ज्ञानी यथाहं लीलयेश्वरः। न हि तस्य विकल्पाख्या या च मद्वीक्षया हता। आदेहान्तात् क्वचित् ख्यातिस्ततः सम्पद्यते मया। दुःखोदकेषु कामेषु जातनिर्वेद आत्मवान्। अजिज्ञासितम् अधर्मो गुरुं मुनिमुपाव्रजेत्। तावत् परिचरेत् भक्तः श्रद्धावाननसूयकः। यावद् ब्रह्म विजानीयान् मामेव गुरुमादृतः। यत्स्त्व संयत षड्वर्गः प्रचण्डेन्द्रियसारथिः। ज्ञानवैराग्यहितस्त्रीदण्डमुपजीवति। सुरानात्मानमात्मस्थं निह्नुते मां च धर्मः। अविपक्वकषायोष्मादम् उष्माच्च विहीयते। भिक्षुर्धर्मः समोहिंसा तप इच्छा वनौकसः। गृहिणो भूतरक्षेज्या द्विजस्याचार्यसेवनं। ब्रह्मचर्यं तपः शौचं सन्तोषो भूतसौहृदं। गृहस्थस्याप्रेरितौ गन्तुः सर्वेषां मदुपासनम्। इति मां यः स्वधर्मेण भजन् नित्यमनन्यभाक्। सर्वभूतेषु मद्भावो मद्भक्तिं विन्दते दृढं। भक्त्योद्धवान् पायिन्या सर्वलोकमहेश्वरं। सर्वोत्पत्त्यप्ययं ब्रह्म कारणमुपयाति सः। इति स्वधर्मनिर्णिक्त सत्त्वो निर्ज्ञातमद्गतिः। ज्ञानविज्ञानसम्पन्नो न चिरात् समुपैति मां। वर्णाश्रमवतां धर्म एष आचारलक्षणः। स एव मद्भक्तियुतो निःश्रेयस्करः परः। एतत्ते विहितं साधो भवान् पृच्छति यच्च मां। यथा स्वधर्मसंयुक्तो भक्तो मां शमियात् परम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां एकादश स्कन्धे अष्टादशो अध्यायः। बोलो वृन्दावन बिहारी लाल की जय। अथ एकोनविंशो अध्यायः। श्री भगवान उवाच यो विद्याश्रुतसम्पन्न आत्मवान् नानुमानिकः। मायामात्रमिदं ज्ञात्वा ज्ञानं च मयि सन्न्यसेत्। ज्ञानिनस्त्वहमेवेष्टः स्वार्थो हेतुश्च सम्मतः। स्वर्गश्चैवापवर्गश्च नान्योऽर्थो मद्रते प्रियः। ज्ञानविज्ञानसंसिद्धाः पदं श्रेष्ठं विदुर्मम। ज्ञानी प्रियतमोतो मे ज्ञानेनासौ बिभर्ति मां। तपस्तीर्थं जपोदानं पवित्राणि तराणि च नालं कुर्वन्ति तां सिद्धिं या ज्ञानकलया कृता। तस्मात् ज्ञानेन सहितं ज्ञात्वा स्वात्मानमुद्धव। ज्ञानविज्ञानसम्पन्नो भज मां भक्तिभावितः। ज्ञानविज्ञानयज्ञेन मामेष्ट्वात्मानमात्मनि। सर्वयज्ञपतिं मां वै संसिद्धिं मुनियो गमन्।
तैयुद्धवाश्रयति यस्त्रिविधो विकारो मायान्तरा पतते नाद्यपवर्गयोर्यत् जन्मादयोश्च यदमि तौ तस्य किं स्युर् आद्यन्तयोर्यदशतोऽस्ति तदेव मध्ये। श्री उद्धव उवाच ज्ञानं विशुद्धं विपुलं यथैतद् वैराग्यविज्ञानयुतं पुराणम् आख्याहि विश्वेश्वर विश्वमूर्ते त्वद्भक्तियोगं च महद्विमृग्यं तापत्रयेणाभिहतस्य घोरे सन्तप्यमानस्य भवाध्वनिश पश्यामि नान्यच्चरणं तवाङ्घ्रि द्वन्द्वात् पत्रादमृताभिवर्षात् दष्टं जनं सम्पतितं बिलेऽस्मिन् कालाहीना क्षुद्रसुखोरुतर्षं समुद्धरैनं कृपयापवर्गैर्वचोभिरासिञ्च महानुभाव। श्री भगवान उवाच इत्थमेतत्पुरा राजा भीष्मं धर्मभृताम्बरम् अजातशत्रुः पप्रच्छ सर्वेषां नोऽनुशृण्वतां निवृत्ते भारते युद्धे शुहृन्निधनविह्वलः श्रुत्वा धर्मान् बहून् पश्चान् मोक्षधर्मान् अपृच्छत् तानहं ते विधास्यामि देवव्रतमुखान् श्रुतान् ज्ञानवैराग्यविज्ञान श्रद्धाभक्त्युपबृंहितान् नवैकादश पञ्चत्रीन् भावान् भूतेषु येन वै ईक्षेताथैकमप्येषु तज्ज्ञानं मम निश्चितं ये तदेव हि विज्ञानं न तथैकेन येन यत् स्थित उत्पत्त्यप्ययान् पश्येत् भावानां त्रिगुणात्मनाम् आदावन्ते च मध्ये च सृज्यात् सृज्यं यदन्वियात् पुनस्तत् प्रतिसङ्क्रामे यच्छिष्येत् तदेव शत् श्रुतिः प्रत्यक्षमैत्यहम् अनुमानं चतुष्टयम् श्रुतिः प्रत्यक्षमैति ह्यमानुं श्रुतिः प्रत्यक्षम् एति ह्यमनुमानं चतुष्टयम्। प्रमाणेष्वन्वस्थानात् विकल्पात् सविरज्यते कर्मणां परिणामित्वात् अविरिञ्चादमङ्गलं विपश्चिन्नस्वरं पश्येत् द्रष्टुमपि दृष्टवत् अदृष्टमपि दृष्टवत् भक्तियोगः पुरैवोक्तः प्रीयमाणाय ते नघ। पुनश्च कथयिष्यामि मद्भक्तेः कारणं परम् श्रद्धामृतकथायां मे शश्वन्मदनुकीर्तनं परिनिष्ठा च पूजायां स्तुतिभिः स्तवनं मम आदरः परिचर्यायां सर्वाङ्गैरभिवन्दनं मद्भक्तपूजाभ्यधिका सर्वभूतेषु मन्मतिः मदर्थेष्वङ्गचेष्टा च वचसा मद्गुणैरणं मय्यर्पणं च मनसः सर्वकामविवर्जनं मदर्थे अर्थपरित्यागो भोगस्य च सुखस्य च इष्टं दत्तं हुतं जप्तं मदर्थं यद्व्रतं तपः एवं धर्मैर्मनुष्याणां मुद्धवात्मनिवेदिनं मयि सञ्जायते भक्तिः कोऽन्योऽर्थो यस्यावशिष्यते यदा आत्मन्यर्पितं चित्तं शान्तं सत्त्वोपबृंहितं धर्मं ज्ञानं सर्वैराग्यम् ऐश्वर्यं चाभिपद्यते यदर्पितं तद्विकल्पे इन्द्रियैः परिधावति रजस्वलं चासन्निष्ठं चित्तं
तं विद्धि विपर्ययम् धर्मो मद्भक्तिकृत प्रोक्तो ज्ञानं चैकात्म्यदर्शनं गुणेष्वसङ्गो वैराग्यम् ऐश्वर्यं चारिमादयः। श्री उद्धव उवाच। यमः कतिविधः प्रोक्तो नियमो वारिकर्षण कः समः को दमः कृष्ण का तितिक्षा धृतिः प्रभो किं दानं किं तपः शौर्यं किं सत्यमृतमुच्यते कस्त्यागः किं धनं चेष्टं को यज्ञः का च दक्षिणा पुंसः किंस्विद्बलं श्रीमन् भगो लाभश्च केशव का विद्या ह्रीः पराकाश्रीः किं सुखं दुःखमेव च कः पण्डितः कश्च मूर्खः कः पन्था उत्पथश्च कः कः स्वर्गो नरकः कश्रुत को बन्धुरुत किं गृहम् क आढ्यः को दरिद्रो वा कृपणः कः क ईश्वरः एतान् प्रश्नान् मम ब्रूहि विपरीतांश्च शतपते। श्री भगवान उवाच। अहिंसा सत्यमस्तेयम् असंगो ह्रीर्सञ्चयः आस्तिक्यं ब्रह्मचर्यं च मौनं स्थैर्यं क्षमा भयं शौचं जपस्तपोः महा श्रद्धातिथ्यं मदर्चनं तीर्थाटनं परार्थेः तुष्टिराचार्यसेवनम् एते यमाः संयमा उभयोर्द्वादश स्मृताः पुंसामुपासितास्तात् यथा कामं दुहन्तिः समो मन्निष्ठिता बुद्धिर्दम इन्द्रियसंयमः तितिक्षा दुःखसम्मर्शो जिह्वोपस्थजयो धृतिः दण्डन्यासः परं दानं कामत्यागस्तपः स्मृतं स्वभावविजयः शौर्यं सत्यं चासं दर्शनं ऋतं चासूनृता वाणी कविभिः परिकीर्तिता कर्मस्वसङ्गमः शौचं त्यागः संन्यास उच्यते धर्म इष्टं धनं नृणां यज्ञोऽहं भगवत्तमः दक्षिणा ज्ञानसन्देशः प्राणायामः परं बलम् भगो म ऐश्वरो भावो लाभो मद्भक्तिरुत्तमः विद्यात्मनिभिदा बाधो जुगुप्सा ह्रीर्कर्मसु श्रीर्गुणानैरपेक्षाद्या सुखं दुःखसुखात्ययः दुःखं कामसुखापेक्षा पंडितो बन्धमोक्षवित् मूर्खो देहाद्यहं बुद्धिः पन्थामन्निगमः स्मृतः उत्पथश्चित्तविक्षेपः स्वर्गः सत्त्वगुणोदयः नरकस्तमोनन्नाहो बन्धुर्गुरुरहं सखे ग्रहं शरीरं मानुष्यं गुणाढ्यो हाढ्य उच्यते दरिद्रो यस्तु सन्तुष्टः कृपणो योजितेन्द्रियः गुणेष्वशक्तधीरीशो गुणसङ्गो विपर्ययः इत उद्धव ते प्रश्नाः सर्वे साधु निरूपिताः किं वर्णितेन बहुना लक्षणं गुणदोषयोः गुणदोषदृशिर्दोषो गुणस्तु भयवर्जितः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां एकादश स्कन्धे एकोनविंशोऽध्यायः। बोलो वृन्दावन बिहारी लाल की जय। त्वदीयं वस्तु गोविन्दं तुभ्यमेव समर्पयेत्।